श्री बटुक भैरव कवचं महादेव उवाच प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेश देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विनाश्मशान भूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शंगे सलील वज्रेषु ज्वरादिव्याधिवह्निषु देव्युवाच कथयामि शृणु प्राज्ञ बटुक कवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा। ओम अस्य श्री बटुक भैरव कवचस्य आनंद भैरव ऋषि त्रिष्टुप छंदः श्री बटुक भैरवो देवता बम बीजं ह्रीं शक्तिः ओम बटुकागेति कीलकं ममाभीष्ट सिद्ध्यर्थे जपे विनियोगः। ओम सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसितांगो मां दिशि रक्षतु सर्वदा। आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मंत्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरव देवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेश देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विनाश्मशान भूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शंगे सलील वज्रेषु ज्वरादिव्याधिवह्निषु देव्युवाच कथयामि शृणु प्राज्ञ बटुक कवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा। ओम अस्य श्री बटुक भैरव कवचस्य आनंद भैरव ऋषि
त्रिष्टुप्छन्दः श्रीबटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पाया देशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरव देवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेषु देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विनाश्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शङ्गे सलीलवज्रेषु ज्वरादिव्याधिवह्निषु देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा ॐ अस्य श्रीबटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्रीबटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा
संहार भैरवः पाया देशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान्मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरव देवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेश देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विनाश्मशान भूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शङ्गे सलीलवज्रेषु ज्वरादिव्याधिवह्निषु देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा ॐ अस्य श्री बटुकभैरव कवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पाया देशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान्मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं
श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदाम् एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः तारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरवसंस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेश देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विनाश्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शङ्गे सलीलवज्रेषु ज्वरादिव्याधिवह्निषु देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदाम् एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन
दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः तारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरवसंस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेषु देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शङ्गे सलीलवज्रेषु ज्वरादिव्याधिवह्निषु देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा ॐ अस्य श्री बटुकभैरव कवचस्य आनंद भैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकागेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः तारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरवसंस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेषु देहरक्षार्थं
कारणं कथ्यतां ध्रुवं म्रियन्ते साधका येन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शङ्गे सलिलवज्रेषु ज्वरादिव्याधिवह्निषु। देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा। ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकागेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा। आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरवसंस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेश देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधका येन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शङ्गे सलिलवज्रेषु ज्वरादिव्याधिवह्निषु। देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा। ॐ अस्य श्री बटुकभैरवकवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकागेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः।
ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरव देवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेषु देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शङ्गे सलीलवज्रेषु ज्वरादिव्याधिवह्निषु देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा ॐ अस्य श्री बटुकभैरव कवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः
वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदाम् एतत् कवचमीशान तव स्नेहात् प्रकाशितम् नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरव देवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेश देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विनाश्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शङ्गे सलीलवज्रेषु ज्वरादिव्याधिवह्निषु देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा ॐ अस्य श्री बटुकभैरव कवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकागेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदाम् एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु
सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरवसंस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः प्रीयतां भैरवो देवो नमो वै भैरवाय च देवेषु देहरक्षार्थं कारणं कथ्यतां ध्रुवं म्रियन्ते साधकायेन विनाश्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शङ्गे सलीलवज्रेषु ज्वरादिव्याधिवह्निषु देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभं गोपनीयं प्रयत्नेन मातृकाजारजो यथा ॐ अस्य श्री बटुकभैरव कवचस्य आनन्दभैरव ऋषिस्त्रिष्टुप्छन्दः श्री बटुकभैरवो देवता बं बीजं ह्रीं शक्तिः ॐ बटुकागेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवश एवतः वामदेवो वनान्ते च वने घोरस्तथावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकिनी पुत्रकः पातु दारास्तुलाकिनीसुतः पातु शाकिनिका पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नः परिभूयते मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भोर्जेरम्भा त्वचिवापि लिखित्वा विधिवत् प्रभो कुम्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः धारयेत् पाठायेद्वापि
सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा सततं पठ्यते यत्र तत्र भैरव संस्थिभिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरव देवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः।